शुक्रीवेणैव मुक्तस्तु सृष्टो दधिमुगकवि राघवं लक्ष्मणं चैव सुग्रीवं चाप्यवादयत् स प्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैर्सहितः शूरैर्दिवमेवोत्पपादः स यदैवागतः पूर्वं तदैव त्वरितं गतः निबध्य गगनात् भूमौ तद्वनं प्रविवेशः स प्रविष्टो मधुवनं तदर्श हरियूदपान् विमदानुत्थितात् सर्वान् मेहमानान् मधुदकम् सदानुभागमद्वीरो बद्ध्वा पुडाञ्जलिम् उवाच वसनं श्लक्ष्णमिदं सृष्टवदङ्गतं सौम्यरोक्षो न कर्तव्यो येदेभिरभिवारित अज्ञानात्रक्षिभिक्रोधात् भवन्तः प्रतिशेषिता युवराजस्त्वमीश्च वनस्यास्य महाबल मौरज्ञात् पूर्वं कृतो दोषस्तं भवनाच्छन्तुमर्हति यदैव हि पिता देभूत्पूर्वं हरिगणेश्वरः तथा त्वमपि सुग्रीवो नान्यस्तु हरिसत्तम आख्यातं हि मया गत्वा पितृव्यस्य वदवनाग इहोभयानां सर्वेषां मेषदेशां वनचारिणाम् स द्वतगमनं श्रुत्वा सहीभिर्हरियूदपै बृहृष्टो न तुरोष्टोऽसौ वनं श्रुत्वा प्रदर्शितम् बृहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः।